ಶ್ರೀ ಸೂರ್ಯದೇವರ ವೀಕ್ಷಿಸಿ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ಆದಿದೇವ ನಮಸ್ತುಭ್ಯಂ ಪ್ರಸೀದ ಮಮ ಭಾಸ್ಕರ ದಿವಾಕರ ನಮಸ್ತುಭ್ಯಂ ಪ್ರಭಾಕರ ನಮೋಸ್ತುತೆ ಸಪ್ತಾಸ್ವರಧಮಾರೂಢಂ ಪ್ರಚಂಡಂ ಕಶ್ಯಪಾತ್ಮಜಂ ಶ್ವೇತಪದ್ಮಧರಂ ದೇವಂ ತಂ ಸೂರ್ಯಂ ಪ್ರಣಮಾಮ್ಯಹಂ लोहितम् रथमारूढम् सर्वलोकपितामहम् महापापहरम् देवम् तम् सूर्यम् प्रणमाम्यहम् त्रैगुण्यम् च महासूरम् ब्रह्म विष्णुमहेश्वरम् महापापहरम् देवम् तम् सूर्यम् प्रणमाम्यहम् बृंहितम् तेजसाम् पुञ्जम् वायुराकाशमेव च प्रभुस्त्वम् सर्वलोकानाम् तम् सूर्यम् प्रणमाम्यहम्।